शिवाय। आप मेरे साथ साथ 3 बार पढ़िए। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। शिवरात्रि पूजा आरंभ करने ब्रोंठ अत पूजा क्या क्या सामग्री लगान तमुक लिस्ट यह। ओम दद, जामुत दद, ग्याव, लाई, दर, पोन, वुश्क, सरशप, तमुल, माश, शक्कर, तेल, पोश, सरोषदी, फल, कंद, चून, नाबद, किशमिश, सब्ज इलायची, क्रुहन मर्ज, कंठगन, सिंदूर, नारवन। सामग्री जमा करित युस पूजा करन वोल आसि सह गि आसन अत बिछवित, तथ पे बिहुन तो बुथ गि अमिस रोजुन पूजा करन वलिस पूर कुन, यानी यपर श्री खसान। तमी हिसाब गि सोरुय वटुक सजवित थवन। वटुक नोट गि आसुन पेठ कन, यानी सह गि वतर पे गि शुरू करुन तो दक्षिणस कुन गि वार वार पत लानी डुल यी कैंसा तुह थवन रामगोड डुलजी यह गो सोरुय थवन, यानी उत्तर पे दक्षिणस कुन लानी सजवित। तो सारी पत गो दक्षिण किन, यानी ये लान खत्म गि उत्तर पे दक्षिण, तत गि पत थवन चून चांगि ब्रोंठ पहन उत्तर कुन गसन ज कवल थवनि, दुप जालुन, कांठगन जालुन तो हेन पूजा कर। गोडनथ गो कलश, कलश पूजा गोड गो कलश त्राउन, तम खुद गि चून आसुन, वटु गि आसुन सारवी पेठ कन, तथ सती गि तथी कलश त्राउन। कलश क्या त्राउन, ओमकार करुन, तथ अंद अंद अष्टदल बनाउन, तथ पे थवन गडवहन, तथ मज थवन ढून, तो तथ सत पोशो सत टेक सत सजाउन, पोशमाल तथ त त्रावन, बस रटन पोश हना अथस मज तो करो कलश पूजा शुरू। ओमकारो यस्य मूलं क्रमपद जठरां छंद विस्तीर्ण शाखा ऋक्पत्रं साम पुष्पं यजुर्वचसफला साथथर्वा प्रतिष्ठा यज्ञे छाया सुशीतो जजगण मदपै गीयते नित्यं शक्ति संध्यात्रिकालं दुरितवैहरा पातनो वेदवृक्ष मुक्ता विद्रम हेमनील धवल छायै मुखै त्रिखेनै युक्ताम् इन्दुनिभादुरात्म मुकुटां तत्तात्मवर्णास्मिकां गायत्रीं वरदाभयाङ्कुशकरां शूलं कपालं गुणं शङ्खं चक्रमथारभिन्दयुगलं हस्ते वहन्तीं भुजी। आयात वरदा देवी त्रिक्षरा ब्रह्मवादिनी गायत्री छंदसा मातर ब्रह्मयोने नमोस्तुते। आयात वरदा देवी त्रिक्षरा ब्रह्मवादिनी गायत्री छंदसा मातर ब्रह्मयोने नमोस्तुते। आयात वरदा देवी त्रिक्षरा ब्रह्मवादिनी गायत्री छंदसा मातर ब्रह्मयोने नमोस्तुते। ओम भद्रं पश्चिम प्रचरेम भद्रं भद्रं वदेम शृणुयाम भद्रं तन्नो मित्रो वरुणो मामहन्ताम् अदिति सिन्धु पृथ्वी वतद्यौ देवीनाम् एकान्द्राणि वरुणान्याग्नीयानां द्यावा पृथिवी पार्थिवो षठ वैष्णव्यो तो देवा दैवी वा अभ्येनु देवीरवो सामहो शर्मणा पत्नी अच्छन्ने पत्रा सचनतां इन्द्राणीं वपोहोयि वारुणानीं स्वस्तोयि आग्नेयं सोमः पीतोयि महीद्यो पृथिवी च नो एमं यज्ञं मे मिख्येत प्रेतानुभरीमाभेतयो यद्ग्रतवत्पयो व्यपरा रिहन्ते दिते बे गन्धर्वस्य ध्रुवे पदे शूना पृथिवी भवान् खेरा नेविषेन् इच्छाना शर्म सप्रेथा उतो देवा अवन्तो नु युतो विष्णु विचक्रमि। पृथिव्या सप्तधामोभि इदं विष्णु विचक्रमि त्रिधान्यदीपद समूढमसि पांसरी त्रीणि पदा विचक्रमि विष्णोर्गुपा अदाभ्या अतो धर्माणि धारयन् विष्णुकर्माणि पश्येत युतु व्रतानि पस्पृश इन्द्रस्य योजा सखा तद्विष्णु परमं पदं सदा पश्यन्त सूर्यः दिवि विचक्षुराततं तद्विप्रासु विपन्यवो जाग्रिमांसाः समिन्दते विष्णुर्यत् परमं पदम्। ॐ गायत्रे नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ सायित्रे नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सरस्वते नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। खेत्रपाल यम कावलि ज़ हुत दक्षिण किन तोहि छि तत् गो त्रावुन तुम्र फलना। अश्मेदि गुरा नाम हर्षम दृष्टि नमा उपो दृष्टि नमा नो दृष्टि नमा ख्याति नमा उपो ख्याति नम मुक्षात्रि नमा शन्नोति नमा उपो शन्नोति नमा सति नमो असति नम जाताये नमो जनिष्मानाये नमो भूताये नमो भविष्यति नमा चक्षे नमा श्रोत्राय नमो मनसे नम वाचे नमा ब्राह्मणी नमा शांताय नमा तपसी नमा भूतं भयं भविष्यत् वषट् स्वाहा नमः। ऋक्साम यजुर्वषट् स्वाहा नमो गायत्री त्रिष्टुभ जगति वषट् स्वाहा नमः। पृथिव्यन्तरिक्षं द्यौ वषट् स्वाहा नमो कृषि वृष्टिर्वषट् स्वाहा नमः। पिता पुत्र पौत्रो वषट् स्वाहा नमः। प्राणो व्यानो पाणु वषट् स्वाहा नमः। भूर्भुवस्वर वषट् स्वाहा नमः। कलशस पे तुमुल तो पोश त्रावन। यो विश्वो चक्षुवतो विश्वतो मुखो विश्वतो हस्तवतो विश्वोत स्वाहा संभावुभ्यां दम्मते सम्पतत्रे ध्यावा पृथिवी जनयन् देवैका ब्राह्मण ब्रह्मणो ब्रह्मवर्चसि जायताम् अस्मिन् राष्ट्रे राजन्ये शिव्याशूरो महारथो जायताम् दृग्दे धेनोर्बुड्डानुड्डान् आशु सप्तिर्जिष्णोरथिष्ठा पौरिन्द्र्युषा सवेयो यवास यजमानस् वीरो जायतां निकामे निकामेना पर्जन्यो वर्षतो फलवत्योर्नौषधिया पचन्तां योग खेमुना कल्पतम्। ईशितुर्जेता इति ब्राह्मणा ईशितुर्जेता वाये वस्तु पाये वास्तु देवो वा सवेता प्रार्पयतु श्रेष्ठोत्तमाये कर्मणि अप्यायदमग्न्यादेव भागं प्रजावति रन्नमि वा ऐक्मामावस्तिन ईशेत मागशंसा परेव रुद्रस्य हेतिर्भ्रणक्तो ध्रुवा अस्मिन् गोपतौ स्यात् बहिर्यज्ञे मानसे पशुन्पाहे यज्ञे मानसे पशुपास दिवैश्चेता सवितु प्रशिष्णु भाव्यां पुष्णास्ताभ्यामादधि गोशतस्य प्रतिष्ठं रक्षा प्रतिष्ठा हाते प्रियमागादिश्येन बर्हिरक्षे मनो न कृत सद्वया वेतिष्ठा वर्वन्तो रिख्यं विहिन्द्रसे परेषुतमस् माधुमुपरि परस्तोरिद्या समाक्षिता तिमारिषत् देव बर्हि शतवर्षं निरुह सहस्रवर्षं व्यवयं रोहिम। आदित्या रासना सिन्द्राण्या सन्नहनं पोषाते ग्रन्थिं ग्रथनातो सुचिमास्ताचिन्द्रस्य त्वा बाहुव्यां वद्येच् बृहस्पतिस्ता मूर्धना हरामि देवं गाममसि तदाहरन्ते कव्वया पौरस्ता देवी जुष्टं ये बर्हिरासद्ये वसु पवित्रमसि शतदारं वसूनां पवित्रमसि सहस्रदारम् ऐक्ष्मावः प्रजया संसृजामि रायस्पोषीन भुला भवन्ति मदो मद्ग्रतवत्प्यन्नो माना जीवा जीवन्तीर्वपो वा सदेम मातरिष्यानु गर्मोऽसि द्यौरसि पृथिवी से विशोदाया परेण दाम्ना होतासि माहा सा विशायो सा विशो वेचा सा विशोदाया होतस्तु को होतो द्रप्सुघ्नयी बृहति नाकाये स्वाहा द्यावा पृथिवीभ्यां सम्प्रेचेदमरेतावरी उर्मेना मधुमस्तमा महेन्द्राधनस्य सातय इन्द्रस्येता भागं सोमीनाथ निस्मित अस्तमसि विष्णवि विष्णु हव्यं रक्षे साप जाग्रत महेतॄणामुवस्तु जमनं मित्रस्यार्यं नाम दुरादर्शं वारोणस्य नहि तेषाम् अमाचेन नादासु वरणिषु ईशिरिपुरगशंसा यस्मै पुत्रासु अद्येति प्रजीवसि मर्त्याय ज्योतियच्छन्ति जस्रं सोमानं स्वरणं कृणोहि ब्रह्मणस्पति कक्षीमन्तं ये औषेजु यो अमीवह वसो यत्पुष्टिवर्धनासना शिशक्तो यस्तरा मानुषं सो अर्षु धृते प्राणं भर्तिस्रक्षाणु ब्रह्मणस्पति। वं गो अत कलशस ब्रोंठ कन पानस दक्षिण किन अथि युस दक्षिण कोन कलशस बन कन दक्षिण तरफ बनिमिस कोनस ती कवरि हन थवन तथ मज पून तथ त्रावन तेल फलना तथ त्रावन तुमुल फलना अर्घ तो बे अगर दर्ब या विष्णुर सह थवन तथ मज तो पत त्रावन। अलग अलग गोडनेथ अख पोश, दोयिम पोश तो त्रेयिम पोश। संवासजामि हृदयं संश्रेष्ठं मनो अस्तो वा संश्रेष्ठा तन्वा संतो वा संश्रेष्ठा प्राणो अस्तो वा संया वा प्रिया तन्वा संप्रिया हृदयानि वा आत्मा वो अस्तो संप्रिया संप्रिया तन्वुमव। वों यह पात्र तुह थोव यह कब्र हन अत मन दर्ब थोमुत या बिस्टुर थोमुत, अगर न तह तेल पोश सह दिवान वन कलशस अमी दी लव। अग्निरायुरसे तस्येति मनुष्या आयुष्कृता तीनस्मै अमुष्मा आयुर्देहि इन्द्रस्य प्राणा स्वते प्राणं ददातो यस्य प्राणस्तस्मै ते स्वाहा पितॄणां प्राणस्ते प्राणं ददतो येषां प्राणस्तेभ्यो वा स्वाहा मारुतां प्राणस्ते प्राणं ददत येषां प्राणस्तेभ्यो वा स्वाहा विशेषां देवानां प्राणस्ते प्राणं ददतो येषां प्राणस्तेभ्यो वा स्वाहा प्रजापते प्राणा परमिष्ठेन प्राणातौति प्राणं दत्तां ययु प्राण ताभ्यां वा स्वाहा यथ सर्पा तत्सर्पे अभू यथ नवमे तत् नवनीतम् अभू यथ अद्रे यथा तद्घृतम् अभू घृतसिदाराम् अमृतस्य पन्थाम् इन्द्रेण दत्तं प्रैतं मरुद्भिः तत्ता विष्णुरनुपश्यत् तत्तेडा गवैरयत् पावमानेन ता स्तोमेन गायत्र्या वर्तन्या पांशु वीर्यूनोद्धरामि सौ बृहतता रथन्तरेण तृष्टो वा भर्तन्या शुक्रस्य वीर्येण वसृजामि स्वम् अग्निस्ता मातृया जगत्या भर्तन्या देवस्ता सवितो नयतो जीवातवी जीवनस्याया सौ देवा आयुष्मन्ता ते अमृतेन आयुष्मन्ता तेषामयम् आयुषायुष्मान् अस्तु सौ ब्रह्म आयुष्मत् ब्रह्मणया आयुष्मत् तस्यायम् आयुषायुष्मान् अस्तु सौ अग्नि आयुष्मान् सौ वनस्पतिवीरायुष्मान् तस्यायम् आयुषायुष्मान् अस्तु सौ निज्ञे आयुष्मान् सौ दक्षिणाभि आयुष्मान् तस्यायम् आयुषायुष्मान् अस्तु सौ सोम आयुष्मान सौ ओषेदिभि आयुष्मान तस्यायम् आयुषायुष्मान् अस्तु सौ ओषेदया आयुष्मतीता अद्भि आयुष्मती तासं तासोम आयुष्या आयुष्मान तो सौ नियमम् अग्ने आयुषि वर्चोसि कृदि त्यगमम् ओजो भारोन संशेषादि माति वास्माति शर्म इच्छु विषि देवा जरोदष्टिर्यथासत् अश्येनु प्राणातौति प्राणं दत्तां तेन जीवो मित्रावर्णयु प्राणस्तौति प्राणं दत्तां तेन जीवो बृहस्पति प्राणा सौति प्राणं दत्ता तेन जीव। वह गो पूर किन क्रमशः पे दक्षिण किन पे पश्चिम किन पे वत्तर कुन तो त्रावन तुमुल फलना अर्घ। ये देवा पुरा सोदु अग्नि नित्रा रक्षुहनस्तेन पांतु तीनु वंतो तिभ्या स्वाहा। ये देवा दक्षिणा सोदु यम नित्रा रक्षुहनस्तेन पांतु तीनु वंतो तिभ्या स्वाहा। ये देवा पश्चा सोदु मारो नित्रा रक्षुहनस्तेन वंतु तीनु वंतो तिभ्या स्वाहा। ये देवा वतरा सोदु मित्रा भरो नितर नित्रा रक्षुहनस्तेन पांतु तीनु वंतो तिभ्या स्वाहा। ये देवा ह्योरकुन अक्षत अर्घ फलना त्राव। ये देवा वपरेश दो सोम नित्रा अवोसोदंतो रक्षो नस्तीना पांतो तीनो वंतो तिभ्या स्वाहा। आग्नि यमं यदम अहम अग्नि रक्षो बे समो संदोह रक्षा संदग्धम रक्षुग्न ये पुरा सजी रक्षुग्नि स्वाहा। नैऋति माये दक्षिणा सजी रक्षुग्नि स्वाहा। वायवी मारुद्भ्या पश्चा स रक्षुः व्या स्वामी ईशान प्रावरुणाभ्यां वतुराभ्या रक्षुःभ्यां स्वाहा। वनकुन सुमाये वपरेश जी अवोसोदोति रक्षुग्नि स्वाहा। अथ युस अत पात्रस मज पाहन अत आलूडन यानी अमि सि वल वतन हन हिश अत पोनिस तो अमि वेस्टर सत रथा पंचवाही दक्षिण पत अमि वेस्टर सत बे दिन लव सारसी सामग्री आपूहिष्टा मयूभवा तानूर्जि ददात न मही चक्षेषे युवा शिव तमुरसा तसे बाजो यतिहना वश्येतिर्यव मातरा तस्मा आरंग माम भूयसे खियाये जन्नथ आपूजन यथा चन आप्याये सो समीतोति विषेता सोम वृष्णिम्बवा भाजसे संगती पुष्पवती प्रसोमती प्रसो फलनिरफलावत अशायव सजत्वरी विरुदा पारुष्णेवा गंधदारां दुरादर्शा नित्यपुष्टां करीशिन ईश्वरीं सर्वभूतानां तामेहुपहोयिषयं कर्मणि वा वानस्पतिमसि प्रतिष्ठं रक्षा प्रतिष्ठाराज प्रियमगादिशेना बर्हिरचे मनोना कृता सदोया वेतिष्ठ वर्वन्तरिख्यं विहि दूर अशे ध्रुव ध्रुवं तं युष्मान् ध्रुवचेतं ध्रुव एवं दुर्वामातं च ध्रुव देवानामशे वह्नेतमं ससेतमं पप्रेतमं। इष्टेतमं देवहूतमं विष्णुक्रमोऽस्याहृतमसि हविदानं ब्रह्मसो महान् मित्रस्य चक्षा प्रीखि वर्ता वातायि वस्वस्ता दूपयन्तो गायत्रीन छन्दसाङ्गिरसद्रुद्रस्ता दूपयन्तो त्रैष्टवीन छन्दसाङ्गिरसत् आद्यस्ता दूपयन्तो जागतीन छन्दसाङ्गिरसत् ऋषिता देवा वैशानरा दूपयन्तो आनष्टवीन छन्दसाङ्गिरसत् इन्द्रस्ता दूपयतु वर्णस्ता दूपयतु विष्णुस्ता दूपयतु बुद्वयन्तम् असस्परि ज्योतिष्पश्यन्त वत्तरं देवं धीवत्रा सूर्यम् अगन्म ज्योतिर्वत्तमं तेजुषे शुक्रमसि ज्योतिरसि दामासि प्रेम देवानामनादिष्टं देवज्ञं देवताभिस्ता देवताभ्यो ग्रहणामि। पानस लागणी टीकरेचे अदुर्यूयं यज्ञो वस्तु दिवा उषे दिव्या पशुभिमि धनाये विशस्मय भूताये ध्रुवो वस्तु देवासप्यनसो ग्रतव देव यज्ञम्। पानस तुमुल फुलहना तो पोषहना लागणी यह वैदि मापोचिष्टा पर्वता एवा विचे चलत इंद्र एवी हे ध्रुवा तिष्ठि हे यज्ञं उदारये। वह जो दर्भ तुझी पानस आसन रूपस मज त्रावन यमं यन्द्रो अदीदर ध्रुवं ध्रुवीन हवेशा हवे तस्मै सुमु अजे ब्रुव तस्मावु ब्राह्मणस्पति। वह गो कलशस दर्भ तुझी हन जो त्रावनी आसन ध्रुवाजो ध्रुवा पृथिवी ध्रुवा सा पर्वता यमी ध्रुवं विषम यदं जगत ध्रुव राजा श्यामसी। पृथ्वी गो वन टोक लागुन तो बे अरंग मही जो पृथिवी चुनो यमं यज्ञं मिमे क्षेत्रं पिप्रतुन भरीमभि वेदिथा पर्वतानां क्षेत्रं बेवर्षे पृथिवी प्रिया भूमिं प्रेतुता महना जुनुषी। निश्चित गणपति गणेशोतामाहो व्यप्रतमं कविराम नृत्य तत्क्रियेते किंच नारी महामर्कं भगवन् चित्रम् अर्च कुमारं माता यवति समब्दं गुहाभ्यवर्ति न ददाते पित्रे अनेकमसि निमेम जना सा पुरा पश्यन्ति निहेतमर्त्वौ अशोपूर्वां रथे मजां हस्तिनादे प्रमोदेनीं श्रेयं देवीं वपहोयि सुमा देवी दशेतां इयं शिष्मभि व्यसखाय वा रोजत्सानुं गिरीणाम् अन्तर्विशीभिः उर्मेभिः परावतग्निम् अवश्य स्ववक्तेभिः सरस्वतीम् अव्ययि सीमजितेभिः कांसस्मेतां हिरण्ये प्राकाराम् आदां ज्वलन्तीं तप्तां तर्पयन्तीं पद्मश्चेतां पद्मवर्णां तां हि उपहोये स्वयं विश्वकर्मा विश्वदेवा विश्वजद् विश्वदर्शिता चिताग्रतस्य दार श्रेष्ठाये समसुषितुं ब्रह्मा देवानां पदवी कवीनां ऋषि विप्राणां महेषु मृगाणां शूनुग्रद्राणां सदितिर्वनानां सुमा पवित्रमतिचिरिवन् प्रेतद्विष्णुस्तुवति वीरेण मृगून भीमा कुचरु गिरिष्ठा यशो रशो विक्रमणीशो देखियन्ति भुवनानि विषायुरुद्रु अग्नौ याप्सो योषिदिशो यो वनस्पतिशो यो रुद्रो विशाभवना विवेशे तस्मै रुद्राय नमोऽस्तु देवाग्निमीडे पौरोहितं यज्ञस्य देवमृत्युज होतारं रत्नदातं ईशितुर्जेता वायेव सुपायेवस्ता देवो वा सवेता प्रार्पयेत श्रेष्ठतमाये कर्मणि अग्न आयाहि भीतोयि गृह्णानो हवे धातोयि निहोता सत्से बरेषि शन्नो देवीरभिष्टोयि आपो भवन्तो पीतोयि शम्युरभि स्रवन्तो नाहं पितृ सवेदत्रामवत्सेन पातं च विक्रमणं च विष्णु बर्हिषि दुयि सद्वया सुतस्य भाजन्तो पितुस्तु यः घनिष्ठा वशक्ति विष्णुवासया कृणोमि तन्मे जुष्ये सुषिप्ये विष्णुहं वर्धन्तोता षष्ठतो यो गिरोमि यूयं पातो षष्ठिभिः सदानां फाल्गुनी शक्तिसहिताय चक्रणी नमः क्रियासहिताय गोविंदाय नमः दुर्गाय नमः त्र्यंबकाय नमः वर्णाय नमः पुरुषाय नमः अग्निशातादिभ्यः पितृगण देवताभ्यो नमः। रात्रिं प्रपोदि जननीं सर्वभूत निवीशिनीं भद्रां भगवतीं कृष्णां विशसि जगतो निशां संवीशिनीं संयमिनीं ग्रहनक्षत्रमहालिनीं प्रपन्नोऽहं शिवां रात्रिं भद्रे पारम ईशमिह नमः। कालरात्रे नमः तालरात्रे नमः रागिरात्रे नमः शिवरात्रे नमः युरुद्रो अग्नौ यप्सो योषिदिषु वनस्पतिषु युरुद्रोष्या भुवनावेशि तस्मै रुद्राय नमोऽस्तु देवा क्षेत्रस्पतिना वयं हितिनीव जयामसि कामशं पूष्यता सनु मृळा कीदृशीं पूर्वे देवपुत्राय हिरकनाथाय देवीपुत्र वटकुनाथाय आग्नेय त्रिपुरान्तकाय भूतबलिभ्या दक्षिणे वेतालराजाय अग्निवेतालराजाय नैऋति अग्निजिह्वाय भूखात्की शिराय पश्चिमी करालाय सुधान क्षेत्रपालाय वायवी कामाख्याय मंगलराजाय वत्री एकपाधाय योगिनी बलिभ्या ईशानी भीमरूपिणी विषक्सेनाय उर्दि तारकाख्याय जयक्सेनाय पाताली हाटकीश्वराय तेजाय मदि राजराजीश्वराय चंडाय नमः नमः समस्त शिवरात्रि हागदेवताभ्यो नमः तत्विष्णु परम पदम सदा पश्यन् सूर्य देवी चक्षुरातं तत्प्रासु विपन्यवो जागृमांसा समिन्दति विष्णुर्यत् परमं पदं पञ्चायतं देवताभ्यो नमः अलङ्करी देवी देवे नमः खिंकरी भगवते नमः सर्वशत्रुघातिन्यै नमः यः राष्ट्राधिपति को भैरवाय नमः यौतीशानो यमरखितारौ चतुरख्यौ पचेरखि नेचख्यसौ ताभ्यां हीनं परिजीहे हे राजन् स्वस्ति चास्म अन्मीवं चिदीहे यत्र वित्तो वनस्पति देवानां गुह्या नामानि तत्र हव्यान्तै मुञ्चामेता हविषा जीवनाय कम ज्ञातो यक्ष्मात्वतो राजो यक्ष्मा ग्राहे जग्राहो यदि वैतथ अनन्तशा इन्द्राग्नि प्रमो मुक्तं हीनम् अङ्गाथङ्गात् लुम्नो लुम्नुम् ख्यातं पर्वणि पर्वणि यक्ष्मं सर्वस्मात् आत्मना तं यदं व्यवृहामीति तद्विष्णु परं पदं सदा पश्यन्ति सूर्याः देवी चक्षुरातं तत्प्रासु विपुण्यभू जागृमांसा समिन्दति विष्णोर्यः परमं पदं गायत्रे नमां भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ऐन्द्राग्नं वर्मबोलं यदुग्रं विश्वे देवा नाद्विदन्ति शूरा तन्नस्त्रायतां तन्वा सर्वतो महतायुष्मन्तु जरामपगच्छेमि जीवम्। वं गो कुन कावल हनि मज तेल तमुल जामुत दद माश छना अन सह थवन कलशस ब्रोंठ कन नबी सावित्राणी सावित्रसे देवस्तासवितो प्रसिद्धो भाव्याम पुष्णास्ताव्याम आदि महागणपति कुमाराय श्री सरस्वती लक्ष्मी विश्वकर्मणे धार देवताभ्या प्रजापति ब्राह्मणे कलश देवताभ्या ब्रह्मविष्णु देवताभ्या चातुर्वेदीश्वराय सांचराय फाल्गुनी शक्ति सहिताय चक्रिणी क्रिया सहिताय गोविंदाय धर्गाय त्रमकाय वर्णाय पुरुषाय अग्निशातादिभ्या पितृगण यागदेवताभ्या कालरात्रे तालरात्रे राजरात्रे शिवरात्रे ही पूर्वे देवी पुत्र हेरकनाथाय देवी पुत्र वाटकोनाथाय आग्नि त्रिपुरांतकाय भूतबलिभ्या दक्षिणी वेताल राजाय अग्नि वेताल राजाय नैऋति अग्निजुहाय भूखातकीश्वराय पश्चिमी करालाय स्थानके त्रिपालाय वायवी कामाख्याय मंगल राजाय वतरी एकपादाय योगिनी बलिभ्या ईशानी भीमरूपिणी विषक्सेनाय उर्दी तारकाख्याय जयसेनाय पाताली हाटकीश्वराय तेजाय मध्य राजराजेश्वराय चंडाय समशिवरात्रि यागदेवताभ्या विष्णु पंचायतन देवताभ्या अभिंकरी देवी हिमंकरी भवानी सर्वक्षेत्रघात्नी हराष्ट्राधिपति अम्को भैरवाय यल तोंडल मात्रम दधि मधु मिश्रम ओम नमो नैवेद्यम नैवेद्यामि नमः। कलशस दीप पोष अर्घ चढ़ाओ। हर्निगर्वासमवर्तताग्रे भूतस्य जाता पत्येरेक आशे सुदादार पृथिवीं ध्यामोति मां कस्मै देवाय हवेशावेदीम या प्राणतो निमेषेत राजापति विशेषे जगतु बभूव ईशयो दपदा चतुष्पद तस्मै देवाय हवेशावेदीम यवोजदा बलदाय से विशो अपास विशेषं यसे देवा यसे छाया यसे मृत्यु कस्मै देवाय हवेशावेदीम इन वग्रा पृथिवी जड इन स्वस्तंबेतम इन नाकं युवन्तरिक्षं व्यमोमि वरीय कस्मै देवाय हविषा विदीम येमी जावा पृथिवी तस्तबान् आधारयत रोदशीर्हिजमानि यस्मिन् व्यत्तुता सुरोयित कस्मै देवाय हविषा विदीम यस्येमि विश्वे गिरोयो महेत सामुद्रं यस्य रसया सहाहो दिशु यस्य प्रदेशा पंचोदेवी कस्मै देवाय हविषा विदीम आपोहयन् महति विषमायु गर्भं ददाना जन्नोयन्तिरग्निं ततो देवानां निर्वर्ता स्वासुरेका कस्मै देवाय हविषा विदीम आना प्रजां जन्नयतो प्रजापति दाता ददातो सुमनस्य माना संवत्सरो यतो वेचाग्रेपान् मयि पुष्टं पुष्टपद ददातो अर्चन्तस्ता हवामहि अर्चन्ता सम्मोदीम अग्निरर्चत उतोयि अर्चत प्रार्चत प्रेमिदसु अर्चत अर्चन्तो पुत्रे वत पोरम दृष्णेम अर्चित अर्चित अर्चित। मोकली कलश पूजा वन गो गोडनेथ योनिस नोव योन तो अत अगर ब्याख जोन अख रोज ब्राह्मण रूपस मन ब्याख रोज यजमान रूपस मन तो अख जोन त्रावे अमिस योन तथ यम जंगी जंगी का लड़की बस यह योनि थोद वचित त्राउन योनि तो जंगी योन रोज तो वन तैयार। यज्ञोपवीतां परममेह पवित्राम प्रजापतिर्यात् सहजमेह पुरस्तात् आयुष्यमग्र्यहां प्रतिमुञ्च शुभ्रां यज्ञोपवीतां। बलमस्तु तेजः। बिहु पत वों गो कलशस ब्रोंठ कन गि आसन थोमुत सन्नि पोतुल। सन्नि पोतुल थवन कुन थालस मज या पहरस मज, क्या अत पे पून त्रावन, सह पून रटन खतर गि तथ जाय आसन, पातर आसन युस जन सह रटित हे। वों गो नार कचलस या अत कवल मज पाहन तुलान, अत पे त्रावन पाहन, वह गई पूजा शुरू। ओम शेषो आसन शोधन मंत्रस्य मेरुपृष्ठशी सुतलं छंदा कुर्मो देवता आसन शोधने विनियोगः। वों करियो तुई दोनवी अथव सत उंगलियों सत सुपर्श कत मेरुपृष्ठशी नमः शरसे गुणको कलस सुतलं छंदसे नमः मुखे मुखस कुर्मो देवताय नमः हृदये हृदयस आसन शोधने विनियोगाय नमः सर्वांगेषु सरसी शरीरस। वों गई ज दर्भ तुज पृथ्वी पे आसन रूपस मज त्रावन। ध्रुवाद्यो ध्रुवा पृथ्वी ध्रुवा सा पर्वताय मे ध्रुवं विषम इदं जगत् ध्रुवो राजा विशामसि। पृथ्वी त्योग करो। ओम प्रीम पृथ्वी आधार शक्ति समालभनं गंधो नमः अर्गो नमः अर्घन पोष पुष्पम नमः। अथन दशन दर सोजन पृथ्वी तयादृता लोका देवे त्वं विष्णुनादृता त्वं च धारय मां देवे पवित्रं कुरु चासनम्। शंकर भगवान सुन ध्यान कर नमस्कार कर रोजन। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजां प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभिप्रेतार्थ सिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नछिदे तस्मै सुगणाधिपतये नमः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सधारमन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरणे त्र्यंबके गौरे नारायणे नमोस्तुते। महाबले महोत्साहे महाभयविनाशने त्राहि मां देवि दोषप्रीखे शत्रूणां वैवर्धने। सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवं have त्वया कार्यम् अस्मद्वैरी विनाशनम्। गुरु ब्रह्मा गुरु विष्णु गुरु साक्षात् महेश्वरा गुरुरेव जगत्सर्वं तस्मै श्री गुरुवे नमः। श्री गुरुवे नमः। परम गुरुवे नमः। परमश्री गुरुवे नमः। परमाचार्याय नमः। आदि सिद्धिभ्यो नमः। दोनवी अथन हंजो उंगलियों सत सुपर्श करुन यानी अंगन्यास करुन सुपर्श करुन यथ जाय बह वन। यो रुद्रो अग्नौ हृदयाय नमः हृदय सुपर्श। यप्सो योषधीषु शिरसि स्वाहा कलस्पर्श। यो वनस्पतिषु शिखाय वषट् सगिस। यो रुद्रो विश्वा भुवनाविवेश कवचाय हूँ वस्त्रं तस्मै रुद्राय नेत्राभ्यां वषट् उच्छन सुपर्श करुन। नमो अस्तु देवा अस्त्राय फट चुटकी मारना। चश्मी तरफो तेल फैलना छकन। अपसर्पंत ते भूता ये भूता भविसंसिता ये भूता भिन्न करतारा तेन शंतु शिवाघिया। प्राणायाम करो। वन जन अत तह ब्रोट कन पात्र यथ मज पून वून अमि सत दिन पानस सारसी शरीरस लवि। तीर्थे स्नियम तीर्थमेव सम्मानानां भवतिमाना शंसुवारुषु धूर्ते प्राणमर्तिश रक्षानो ब्राह्मणस्पति। वन गो पवित्र धारण करुन तो सह गो अनामिका उंगली। अनामिका उंगली गई सो उंगुज यस जन सारे खुद लॉकट उंगुज तथ सत उंगुज तथ वन अनामिका उंगली। तो तथ मज गो पवित्र धारण करुन पवित्र लागुन। वसो पवित्रमसि शतधारं वसूनां पवित्रमसि सहस्रधारम् ऐक्ष्मा वा प्रजया संसजामि रायस्पोषेण भोला भवन्ति। वों करियो तुम पाने मजन उंगलि सत पानस ट्योक बे। अर्घ पोश ति लाग। परमात्मने पुरुषोत्तमाय पंचभूतात्मकाय विश्वात्मने मंत्रनाथाय आत्मनि नारायणाय आधार शक्त्यै समालबनं गंधो नमः अर्घो नमः पुष्पम नमः। चोंगिस ट्यूक अर्घ तुपोष लागू। स्वप्रकाशो महादीपा सर्वतस्तिमिरापः प्रसीद मम गोविंद दीपूयं परिकल्पितः। दुपस इथे पे ट्यूक लागुन तो अर्घ फलना तो पोष चढ़ावन। वनस्पतिरसो दिव्यो गंधाढ्यो गंधवुत्तमा आहानं सर्वदेवानां धूपूयं प्रतिगृह्यता। थालस मज एक रचना इथे पे अर्घ पोष चढ़ावन। नमो धर्म निदानाय नमः स्वकृत साक्षिणी नमः प्रत्यक्ष देवाय भास्कराय नमो नमः। वह गो अथ सनि पतलिस पे अमि कवल सत पाहन त्रावन। यत्रासि माता न पिता न बंधु भ्रातापि नो यत्र सुहृज्जनश्च न ज्ञायते यत्र दिनं न रात्रि तत्रात्मदीपं शरणं प्रपद्ये। आत्मनि नारायणाय आधारशक्ति धूपदीपसङ्कल्पात् सिद्धिरस्तु। धूपो नमः दीपो नमः। ॐ तत्सद्ब्रह्म। अतितावत्तिथौ अद्य फाल्गुनमास कृष्णपक्षे महापर्वणि त्रयोदश्यां रविवासरान्यतायां महागणपति कुमाराय श्री सरस्वती लक्ष्मी विश्वकर्मणे धारदेवताभ्यः प्रजापति ब्रह्मणे कलशदेवताभ्यः ब्रह्म विष्णु महेश्वर देवताभ्यः चतुर्वेदीश्वराय सानुचराय मासपति नारायणाय फाल्गुनी शक्तिसहिताय चक्रनी क्रियासहिताय गोविंदाय दुर्गाय त्र्यंबकाय वरुणाय पुरुषाय अग्निशाता दिव्या पितृगण देवताभ्या भगवती भवाय देवाय उग्राय देव भीमाय देवाय ईशानाय देवाय ईश्वराय देवाय महादेवाय पार्वती सहिताय परमेश्वराय देवी पुत्र वटकनाथाय कालरात्रि तालरात्रि रागिरात्रि शिवरात्रि समशिवरात्रि ध्याग देवताभ्या धूप दीप संकल्पात् सिद्धिरस्तु। धूपो नमः दीपो नमः। अपसवीन खोवुर थवन नठ कहीं त्रावन पोनस पे बे सही पत नमः पितृभ्या प्रीतिभ्यो नमो धर्माय विष्णवे नमो यमाय रुद्राय कांतारपते नमः। नमः पितृभ्यः प्रीतिभ्यो नमो धर्माय विष्णवे नमो यमाय रुद्राय कांतारपते नमः। नमः पितृभ्यः प्रीतिभ्यो नमो धर्माय विष्णवे नमो यमाय रुद्राय कांतारपते नमः। ॐ तत्सद्ब्रह्मादितावतिथवद्येः फाल्गुनमासे कृष्णपक्षे त्रयोदशां रविवासरान्यतायां वं यम सुन तुम तर्पण करान त्रेश दिवान पितामहे प्रपितामहे समस्त माता पितृभ्या द्वादश दैवतीभ्या पितृभ्या धूपस्वदा दीपस्वदा। वह गो दुछन वन अत थवन कवल हन तुम छो ब्रो कन यम सत पून मेनान अत गई पान रत छनान अत गई त्रे पोश त्रावन अलग अलग गोडनथ अख पोश दोम पोश त्रेम पोश। संवा सजामि हृदयं संशिष्टं मनोऽस्तु वा संशिष्टा तन्वा सन्तु वा संशिष्टा प्राणो अस्तु वा समया वा प्रिया तन्वा संप्रिया हृदयानि वा आत्मा वो अस्तु संप्रिया संप्रिया तनु मम। अमी जाल सत गो अत सनि पतलिस वटकस सारनी यह अत तुह थोमुत अत गई लबि हन अश्विनो प्राणा तौति प्राणं दत्तां तेन जीवो मित्राभरणयो प्राणा तौति प्राणं दत्तां तेन जीवो बृहस्पति प्राणा सोति प्राणं ददाति तेन जीवो। समस्त शिवरात्रि देवताभ्या जीवादानं परिकल्पयामे नमः। वन गो अर्घ फलना अथस मज बे दर्भ जुतजि हन थवनी। ओम भू पुरुषमावाहयामि नमः, ओम भुवा पुरुषमावाहयामि नमः, ओम सा पुरुषमावाहयामि नमः, ओम भू पुरुषमावाहयामि नमः, ओम भुवा पुरुषमावाहयामि नमः, ओम सा पुरुषमावाहयामि नमः, ओम भू पुरुषमावाहयामि नमः, भुवा पुरुषमावाहयामि सा पुरुषमावाहयामि नमः। घावं भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्सद्ब्रह्म अधितावतिथवद्ये फाल्गुनमास कृष्णपक्षस्थितौ महापर्वणि त्रयोदश्यां वासरान्यतायां भगवतः भवसदेवस्य शर्वसदेवस्य पशुपतिदेवस्य उग्रसदेवस्य भीमसदेवस्य ईशानसदेवस्य महादेवस्य पार्वती सहितस्य परमेश्वरस्य देवी पुत्र वटकनाथस्य कालरात्र्या तालरात्र्या शिवरात्र्या समशिवरात्रि देवतानाम् अर्चाम् अहं करिष्ये हुं कुरुषु। अर्घ फेकि पे छकनि यम दरबि तुजि हंज गई निर्मालस मज त्रावनि फेकि पे गई वुश्क सरशप। तेल फल हना छकन। शंकर मूर्ति भी सन पतुल तथ ब्रोट कन गई वन यम ज दरबि तुझ हन त्रावन। विशेषर महादेव राजराजेश्वरेश्वर आसनम देवमीशान दासीहम परमेश्वर। भगवता देवस्य ईशान देवस्य महादेवस्य पार्वती सहितस्य परमेश्वरस्य यदमासनम नमः। वन गो जन वटुक अत सारनी यम पात्र तह थमित सारनी ज दरबि तुझ हन ब्रोट कन त्रावनि। देवी पुत्र वटकुनाथाय कालरात्र्या तालरात्र्या शिवरात्र्या समशिवरात्रि देवतानाम इदमासनम नमः। वन गो अर्घ फलना दरबि तुझ हन थवनि अथस मन थवनि दबावित अथस मन नोठ सत। भगवती भवाय दिवाय शर्वाय दिवाय उग्राय दिवाय पशुपति दिवाय रुद्राय दिवाय भीमाय दिवाय ईशानाय दिवाय ईश्वराय दिवाय महादेवाय पार्वती सहिताय परमेश्वराय देवी पुत्र वटकुनाथाय कालरात्रि तालरात्रि समशिवरात्रि देवताभ्या युष्मान पूजयामि ओम पूजये। दरबि तुझ रटनी अथस मंज तुमुल फल हन फिक्यो पे छकन तो नो तुमुल फल हन अथस मंज बे रटन। भगवंतं भवं देवं शर्वं देवं रुद्रं देवं पुष्पतिं देवं उग्रं देवं भीमं देवं ईशानं देवं ईश्वरं देवं महादेवं पार्वतीसहितं परमेश्वरं देवीपुत्र वटकुनाथं कालरात्रिं तालरात्रिं शिवरात्रिं समशिवरात्रि देवता आवाहिष्यामि आवाहये। यह सन पतुल तुम ब्रोट कन अत गो ओश पोश त्रावन ओश बरगहना बरगहना। लिंगिरि बाहक्त दया क्षणमा त्रमेः कहं स्थानं विधाय भवमात्वीतां पुराहारे सर्वेषु वेषु मयि कमला धिरूढ पूजां ग्रहान् भगवान् भव मे द्युतशीता भूमिजलाच् पवनात् अनलात् हिमांशुः उष्णार्चशुः हृदयतो गगनात् समीहिते लिंगे सन्ह मणिमये मथनो ग्रहार्थं भक्त्यै कलह भगवान करसन निदानं भगवान पार्वतीनाथ भक्तानुग्रह कारक अस्मदयानुरोधेन सन्निधानं कुरु प्रभु। गायत्री मंत्र मिस मिलित पढ़ियो सारी त्रे लटि। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओश त्रावुन शंकर भगवान इत्याहुत गायत्रीं त्रिसमश्चारि तत्त्ववत् मनसा चिन्तये देवे देवमात्मनि पूजितेजो रूपं तथाख्यप्ता प्रतिमायां पनर्हिजीत्। वुश्क फलना फिक्यो पे छकित गो प्राणायाम करो। खास अर्घ फलना अथस मं अथस पे दोरिस खासस मं पोन त्रावुन। पाजार्थं वदकं नमः शन्नो देवीरभिष्टयि आपो भवन्तो पीतयि शम्योरभि स्रवन्तन। रटिव यह अथस मं कवल यह पाज यानी सारनी देवताहन खोर छलन खतर पून अर्पण करान। भगवंता पाजम पाजम अथ मं पोशहन यस अमि पोश सारसी लव दी। महादेव महेशान महानंदे परात्पर ग्रहाण पाजम मद्दत्तम पार्वती परमेश्वर भगवते भवाय दिवाय पार्वती सहिताय परमेश्वराय देवपुत्र वटकुनाथाय कालरात्रे तालरात्रे शिवरात्रे समशिवरात्रि देवताभ्या पाजम नमः। पादिशेषम निवारयेत यज बचो सूत्रो निर्मालस मन खास अर्घ फलना अथस मन अथ त्रो दरबि तुलना ती ग्याव जामुत दोद वुश्क सरशप अथस पे दोरिस खसस मन पोन त्रावन। पुनः शन्नो देवीरभिष्टयि आपो भवन्तो पीतयि शम्योरभि स्रवन्तन। रोटी भी अथस मन भगवन्तो अर्घ्यम अर्घ्यम अथ मन पोशहन यस अमि पोश सारसी लव दी। त्र्यम्बकेशि सदा दार व्यपदां प्रतिघातक अर्घ्यं ग्रहान् देवेशे सम्प सर्वार्थ साधक भगवन् भवदेव पार्वती सहित परमेश्वर देवी पुत्र वटकनाथ कालरात्रि तालरात्रि रागिरात्रि शिवरात्रि समशिवरात्रि देवता इदं वो अर्घ्यं नमः। शंकर भगवान शिवन पंचदश स्नान करुन पोनिस मंज यम सि तमिस स्नान करियो तथ पोनिस मंज त्रावुन दोद ओम दोद जामुत दोद माश ग्याव मधुरे रत्ना सर्वौषधि अर्घ चूक फल फूल तो सोन पून सरशफ बे सुगंध द्रव्य आसन तम त्रावन बस त्रयो शंकर भगवान पे पून घंटा अगर सह वाय असंख्याता सहस्राणि रुद्रादेः भूम्यां तेषां सहस्रयोजनिव तन्नानि तन्मसि युष्मन् मोहचरणभिन्तोलिखि भवादि तेषां सहस्रयोजनिव तन्नानि तन्मसि नीलग्रीवाशिते कण्ठा शिवं रुद्रावोपासित तेषां सहस्रयोजनिव धन्नानि तन्मसि नीलग्रीवाशिते कण्ठा शर्वादाख्यमाचरा तेषां सहस्रयोजनिव धन्नानि तन्मसि इव निशोषिष्मिञ्जरा नीलग्रीवा वेलोहिता तेषां सहस्रयोजनिव धन्नानि तन्मसि योनिशो विवेदन्ते पात्रेषुप्यवहतो जनान् तेषां सहस्रयोजनिव धन्नानि तन्मसि भूतानाम् अद्ये पतयो विशिखासा कपरिदेना तेषां सहस्रयोजनिव धन्नानि तन्मसि ये पोथीनां पथे रख्येय ऐडम्रेडाभ्योदा तेषां सहस्रयोजनिव धन्नानि तन्मसि ये तीर्थानि प्रचरन्ति श्रेकावन्तो निशृङ्गेन तेषां सहस्रयोजनिव धन्नानि तन्मसि ये एतावन्तो वा भूयांसो वा दिशु रुद्रावितिष्ठरि तेषां सहस्रयोजनिव धन्नानि तन्मसि नमो अस्तु रुद्रिभ्यो ये दिवे एषां वर्षमिश्वातिव्युदशे प्राचीदशे दक्षिणादशे प्रचीदशे उच्चीदशुर्दात्यभिनमस्तो तेन मृळयन्तो तेयं दिष्णु यस्तो नु दिष्टि तमेषां जम्बी ददामि नमो अस्तु रुद्रिभ्यायन्त्रिके ईशां वातिश्वातिव्युदशे प्राचीदशे दक्षिणादशे प्रचीदशे उदिशीदशुर्दातिभिनमस्तु तेन मृळयन्तो तेयं दिष्णु यस्तो नु दिष्टेः तमेषां जम्बी दद्मः नमो अस्तु रुद्रिभ्यायि पृथिव्याम् ईशमनमीश्वातिभ्योदशे प्राचीदशे दक्षिणादशे पृच्छीदशे उच्चीदशुर्दातिभ्यो नमोऽस्तु तेन मृळयन्तो तेयं दिष्णु यस्तो नु दिष्टे तमेषां जम्बी दद्मः ॐ भूर्भुवः स्वः तत्वितुर्हरिण्यं भर्गो दिवस धीमहि द्युना प्रचोदयाख्यश्च शुक्ष उष्णाच उग्राच भीमाच राष्ट्राच बीभत्साच वैशन्ताच शार्दूलहाकाचानि राकाचामि वाचान् हुतिश्च नैऋत्ये सा अग्निर्वर्तिमतीं स्तन्वन्ताभिगच्छ युष्मान् दिष्टे यं च वयं दिष्मा तमर्पये ॐ यो रुद्रो अग्नौ यप्सो योषिदेषु वनस्पत्यो यो रुद्रो विश्वाभुवनावेश तस्मै रुद्राय नमोऽस्तु देवा भगवते भवाय देवाय उमा सहिताय शिवाय पार्वती सहिताय परमेश्वराय श्रीपुत्र वटकुनाथाय पंचदश स्नानं परिकल्पयामि नमः। वं गो बेय अत नोव जल तथ त त्रावुन तुमल फलना जामुत दोद तेल माश ग्याव तर्पण हन करें ब्रह्मादया देवा तृप्यन्ता वन थवुन हटिस मन योनि अलून तर्पण हन करें कंठोपवीति सनकादया ऋषिया तृप्यन्ता तृप्यन्ता गुखो योनि नोटिकिंग तर्पण हन करें अपसवीन अग्निशाताधिया पित्रा तृप्यन्ता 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 वंगो दुच्छन योनि ओम नमो देवीभ्यः हटिमन योनि कंठोपवीति स्वाहा ऋषिभ्यः गुखो योनि स्वदा पितृभ्यः वंगो दुच्छन योनि आब्रह्मस्तं पर्यन्तं ब्रह्माणं सचराचरं जगत्त्रिपितु त्रिपितु त्रिपितु एवम् अस्तु। वं गो अत कावरि मंज बे शोद पाहन तो त्राउन सन्य पत्रिस पे त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् इव बन्धनात् मृत्युर्मुक्षीमामृतात् शिवरात्रि देवताभ्यः मन्त्रगुडकं परिकल्पयामि नमः। वंशी आलत आरात्रिका खोवरिस अथ खोवर अथ तथ मंजस थवन पान रच हना अर्घ फल हना तो जन न्योठ तो तथ सत अंगुज सह ये पे मुश्क तुलान तिथे पे तथ मज तुमुल फल हन थवन तो शंकर भगवानस आलनावन पत खोवर फेट पेट त्रावन। आरात्रिका ग्रहणन्तो भगवद्भक्ता भूता प्रसाद पंचभूताश्च भूता तेषाम् अनुचराश्च ये तृप्यन्तो वौषड् भगवती भवाय देवाय पार्वती सहिताय परमेश्वराय शिवरात्रि देवताभ्यः आरात्रिकां परिकल्पयामि नमः। वों कुन यह स्पर्श यानी नठ तो नठ सत अंगुच तो तम कर शंकर भगवान स्पर्श पत कर अछन स्पर्श। भवाय देवाय उमास्ताय शिवाय पार्वती सहिताय परमेश्वराय नेत्र स्पर्शनम नमः। वन यह पतुल अत तुलन तो यह वन तुलन यह जान जाए थाल हना ब्या थवन या ब्या जाए हना बुजर पीठ हना कैसा यह तथ पे पोश वोश बिछावन तो अतथ वन यह तथ पे थवन तो तथ पे पूजा कर। ओम आसनाय नमः वृषभासनाय नमः पोश हन त्रावन गोड तल। आसनाय नमः वृषभासनाय नमः शद्दल पद्मासनाय नमः सहजदल पद्मासनाय नमः। अत गई खेन लागन कोंग ट्यूक अत गई रोप वरख लागन तो लागन पोश यानी पूजा करें। आदीनामगदं दिव्यं व्याधीनां मूलक्रन्तनं उपद्रवाणां झलनं महादेवम् उपास्महे। हम पापी पाप क्षपन निपुणः शंकर भवान अहं भीतो भीता भैव्यतरणे ते व्यसनिता अहं दीनो दीनो धरण विधि सहज संयुतर न जाने हम बख तुम करो सकल शोचे मयि कृपा जनास्त्वत्पादाब्ज श्रवण मनन ध्यान निपुणः स्वयं तेन्यस्तीर्णा न खलु करुणः तेषु करुणा भवेलीने धीने मयि मनन हीने न करुणा कथं नाथ ख्यातस्त्वमसि करुणः स गरयति मह्यमुनापारं ते परम विदुषो ये सदृशी सुततिर्ब्रह्मादीनामपि तद्वसन्न त्वयि गिरः अथा वाचा सर्वः स्वमति परिणामावधिग्रनन् ममापेशस्तोत्रे हरिनिरपवादः परिकरः उतीतः पन्थानं तव च महिमः वाङ्मनसयोर् अतत् व्यावृत्त्यायं चकितमभि दहते श्रुतिरपि सकस्ये स्तोतह्यः कतिविद्गुणः कसि विषीयः पदे त्वर्वा चिह्ने पतति न मनः कस्य वचः मधुस्फीता वाचा परमम् अमृतं निर्मितवतस् तव ब्रह्मन् किं वा कपिसुरगुरुर्वेस्मै पदं मम तेतां वाहिनीं गुणकथन पुण्येन भवतः पुनामि तीर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यः तज्जगत् उदयरक्षा प्रलयीकृत त्रयी वस्तु व्यसितं तिसृषु गुणभिन्नास्तनुषु अबज्ञानाम् अस्मिन् वरदरं निहीयाम् अरमणिं विहन्तुं व्याक्रोशिं विदधत् यः हि के जडदिया किमिहा किं कायः सकल किं उपायस्त्रभुवनं किमादारो धाता सृजति किं उपादानम् इति च अतर्क्यैश्वर्ये हेतो यनवसर दुसिथो हत दियः कुतर्कोऽयं काञ्चिन्मुखरयति मोहायि जगताम् अजन्मानो लोकः किम् अवयवन्तोऽपि जगताम् अधिष्ठाता रमः किं बहुविधिरनहाद्रेति भवति। अनीशो वा कुर्याद् भुवन जनने कः परिकरो यतो मंदास तां प्रेत्यमरवर संशेरत इमे। त्रयी सांख्यं योगः पशुपतिमतं हि वैष्णवम् इति प्रभिन्ने प्रस्थाने परमिदम् अधः पथ्यम् इति च रुचीनां वै चित्र्यात् ऋजुकुटिल नाना पथजुषां ननामेको गहिम्यस्त्वमसि पै सहामार्णव इव मुहोक्षाखा तहांगं परशुरजिनं भस्म फणिना कपालं चेतिय तव वरदतन्त्रोपकरणं सुरास्तां तां रेदिं ददति तु भवद्भ्रूप्रणीहितां न हि स्वात्मा रामं विषयमृग तृषिणः भ्रमयति ध्रुवं कश्चित् सरेवं सकलमपरहस्तु ध्रुवमिदम् पुरो द्रव्या द्रौवे जगति गदति व्यस्त विषये समस्तेपे तस्मिन् पुरमथन तैर्विस्मित इव सुत्वं जिह्वे मेहे त्वा न खलु ननु दृष्टा मुखरता तवैश्वर्यं यतेनात्यथोपरि विरिहिञ्चो हरेरधः परिच्छेतुं यः तौ अनलम् अनलः स्कन्दे वपुषः ततो भक्ति श्रद्धा बरगुरु गृणतेभ्यां गिरीशियत् स्वयं तस्ते ताभ्यां तव किमनुवृत्तिर्न फलति अयतनाथा सहाद्ये त्रिभुवनम् अवैरवितिकरम् दशास्यो यत् बाहून् अभ्रतरन् कुण्डो परेवशान् शिरः पद्मा श्रेणी रचित चरणाम्बोरुहबले स्थिरायास्त्वत् बखते त्रिपुरहर विस्फूर्जितम् इदम् अमुष्ये त्वत् सेवा समधिगत सहारहं भुजीवनं बलात् कैला सेपे त्वथ दिवस तहो विक्रमयतः अलभ्यापा ताले प्यलस चलितांगोष्ठ शिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपच्युतो मोह्यति खला यथहृद्यं सूत्राम्नो वरद परमोश्चैरपि सति अधश्चक्रे भानः परिजनविधिः ये त्रिभुवन न तच्चित्रमे तस्मिन् तर्हि त्वत् चरणयोर् न कस्याप्युन्नत्यै भवति शिरसः स्त्वयि भनतिः अकाण्डे ब्रह्माण्ड खेचकितदेवासुरकृपा विधीयस्यासीथ्यस्त्रणयन् विषं संहृतवता सकल्माशा कण्ठे तव न कुरुते न श्रियमुः विकारूपे शिलाज्ञो भुवन वै भङ्ग व्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो ये विशिखा सपश्यन् ईशे त्वां इतरसुरसाधारणमभूत् स्मरः स्मृतैव्यात्मः नहि वशिषु पथ्या परिभवः मुहिपादा गहाताद् सहसा संशयीपदम् पदं विष्णु ब्रह्म्यद्भुज परिगृगुन् ग्रहगणं मुहुर्द्यौर्धौस्थ्यं याति निभृतजटः ताडिततटा। जगद्रक्षा यैः त्वं नटसि ननु वाहमहे विभुता व्यापी तहारा गणगुणत फेनोद्गमरुचिः प्रवाहो वा राहं यः पृषत लघु दृशितः शिरसते जगद्दीपा कहारहं जलदिवलयं तेन कृतमि तेनैवो नेहेयं धृतमहिम दिव्यं तव वपु रथ क्षोणी यनेता शतधृतिरगेन्द्रो धनरथो रथांगे चंद रहार कहो रथ चरण पानी शरयति दिदक्षोस्ते कोहो यम त्रिपुर तृणमहाडंबरे विधि विधीयैकृ धंतो नखल पर तंत्रा प्रबुदिया हरिस्ते सा हसीरं कमलबलम् आहादाये पदेयो यदि कोने तस्मिन् निजमुदहरहत् नेत् कमलं गतो वक्तु गृहे का परिणतिमसहे चक्रे वपुषा त्रियाणां राक्षाये त्रिपुरहरे जागर्ति जगेतां कृतौ सुफ्ते जाग्र त्वमसि फल योगे क्रतुमतां को कर्म प्रद्वहस्तं फलति पुरुषाहारादनमृते अतस्तामुत् प्रेखे क्रतुषु फल धान प्रतिभुवम् श्रुतौ श्रद्धां बहदा दृढपरिकरः कर्मसु जन क्रिया दक्षो दक्षः क्रतुपतिरुदीशस्तनुव्रता ऋषीणामार तेजं शरणद सदस्यासुरगण क्रतुभ्रंशस्त्वहत्ता क्रतुफलविदान् व्यसनिनो ध्रुवं कर्तु सहदा विदुरमविचारायि मखा प्रजानाथं नाथ प्रसवमभि कमहे स्वां दुहितरं गतं रोहित भूतां निर्मयिष्मृष्यसि वपुषा धनुष्पाणेर्यः तं दिवमपि सपतिराक्रतम् अमुं त्रसन्तं ते ध्याप्ये त्यजति न मघव्याद्रभसः अपूर्वं लावण्यं विवसनतनोस्ते विमृशता मुनीनां दाराहान्नहं समजनसकोपवितिकरा यतो भग्ने गोहे सकथपि सपरेयां विदधतां ध्रुवं मोक्षोऽश्लीलं किमपि पुरुषार्थ प्रसविते स्वलावण्या शमसा द्रतुधनुषमहन्नः ये तृणवत् पुरः पुरुष्टमे दृशिता पुरमथन पुषिपायुधमपि यदि स्त्रैणं देहे वीयं निरतदेहार्धघटनात् अवैते त्वाम् अदावत वरद मुग्धायुवतया श्मशानेशा क्रीडा स्मृहर्पिशाख्यः सचर चिता भस्मा लेपा स्रगपिनक रोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि सुमरे तृह्णां वरद परमं मङ्गलम् असि मनः प्रत्यक् चित्ते सविदमव दाहायात् मरुता प्रहृष्यत्रो महाना प्रमुदसले लोहोत्सञ्चिते दृशा यदा लोक्या लादं हृदयवनिमहज्जामृतमये ददुत्यन्तस्। तः त्वं किमपि यमिनस्तात् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहस्त्वमापस्त्वं व्योमः त्वमुदरनिरात्मा त्वमिति च परिच्छिन्नाम् एवमे त्वयि परिणतां बिभेरतु गिरं न विद्मस्तत्तः त्वं वयं यः तु यः त्वं न भवसि। त्रिचस्रो वृहेति स्त्रुवनम् अथो त्रिने अपि सुरान् अकाराद्यै वर्हे नहि त्रिभिरभिदधः तीर्न विकृति तुरीयं ते दाहाम ध्वनिभिरनु संधानम् अनुबी समस्त व्यस्तमेतां शरणदघ्रनत्योमिति पदं भवाशर्वो रुदिरा पशुपतिरथो ग्रासः महान् तथा भीमे शहानहो इति यथ अभिधानः टकम् इदम् अमुष्म्यन् प्रेते कमे प्रविचरत देव श्रुतिरपि प्रियायास्मै धाम्नि प्रणिहत नमः स्योऽस्मि भवते वपुष्प्रादुर्भावात् अनुमितम् इदं जन्मनि पुरा पुरारेणै वाहं क्वचिदपि भवन्तं प्रणतवान् न मन्मुक्ता सम्प्रेत्यतनुरहम् अग्रेऽप्यनतिमान् महेशेख्यन् तैर्यं तथिदमपि राहाद्वयम् अपि महेशेख्यन् तैर्यमे तथिदमपि राहाद्वयमपि नमो नेदिष्ठाये प्रेदवदविष्ठाय च नमो नमः क्षोदिष्ठाये सुमृहर महेष्ठाय च नमः नमो वर्षिष्ठाये त्रयन ये विहिष्ठाय च नमो नमः सर्वस्मै ते तथिदम् अतिसरेवाय च नमः। बलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसकृते सतो द्रक्तौ मृडाय नमो नमः ब्रह्मपदे निस्त्रयी गुणे शिवाय नमो नमः कृषिपरिणत चेता क्लेशिवश्यं क्वचिदं क्वचितौ गुणसीमो लङ्घिनी शेषथ्रेदे इति चिकितमन्दे कृतिमां भक्तिराधात् वरद चरणयोस्ते वाक्यपुष्पोपहारम् असतगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतर्वर्षाखा लेखनी पत्रमुरुवी लिखिते गृहीता शारदा सर्वकालं तथपि तौ गुणानां पारं नयाति। ॐ शिवार्पणमस्तु। वंचू शंकर भगवानस पोषण त्रावन पे कालाग्नि रुद्र सर्वज्ञ वरदा भयदायको वस्त्रं ग्रहाण देवीशी देवस्त्रोपशोभितं समशिवरात्रि देवताभ्या वस्त्रं परिकल्पयामि नमः। वंचू यज्ञोपवीत आसन त्रावन तो तम बदल त्रयो पोषण यज्ञोपवीतां परममे पवित्राम प्रजापतेर्यत् सहजमे पुरस्तात् आयुष्यमाग्न्यां प्रतिमुञ्च शुभ्रं यज्ञोपवेतां बलमास्तु तेजः। समशिवरात्रि देवताभ्या यज्ञोपवीतं परिकल्पयामि नमः। वं गौ शंकर भगवानस पेख्यन। वटकस ट्यूक इन सारे बे टेकर झिना लागन। त्रिपुरांतक देवी शे पार्वती प्राणवल्लभ ग्रहाण गंधम काश्मीर चंद्र चंदन कल्पितम भगवती भवाय दिवाय सारे लागन ट्यूक भगवती भवाय दिवाय महादेवाय ईशानाय दिवाय उमास्ताय शिवाय पार्वती सहिताय परमेश्वराय देवी पुत्र वटकुनाथाय कालरात्रि तालरात्रि शिवरात्रि समशिवरात्रि देवताभ्या समालवनम गंधो नमः। क्यों गई छालें वह गई पोष लागें। सदाशिव शिवानंद प्रदान करणीशोर पुष्पाणि बेलपत्रादि विचित्राणि ग्रहाणामि भगवते भवाय दिवाय उमा सहिताय शिवाय पार्वती सहिताय परमेश्वराय देवी पुत्र वटकुनाथाय कालरात्रि तालरात्रि शिवरात्रि समशिवरात्रि देवताभ्या अर्गो नमः पुष्पम नमः। वह गो थोद वथित अगर घंटा छे तो दुपहन तुलन घंटा त वाइन आस तो दुप तुलन सह थवन कुन पात्रस मज तो रटुन सह आलनावन। दूर अशे ध्रुव ध्रुवं तं युष्मान् ध्रुव चेतं ध्रुव एवं ध्रुवामातं च ध्रुव देवानामशे वहनेतमं सस्येतमं पब्रेतमं इष्टेतमं देवहूतमं विष्णुक्रमोऽस्या हृतमसि हविदानं ब्रह्मसो महान् मित्रशता चक्षा प्रीखि वर्ता वातायि वस्वस्ता दूपयन्तो गायत्री छन्दसाङ्गिरसद्रुद्रस्ता दूपयन्तो त्रैष्टवीन छन्दसाङ्गिरसत् आद्यस्ता दूपयन्तो जागतीन छन्दसाङ्गिरसत् ऋषिता देवा वैशानरा दूपयन्तो आनष्टवीन छन्दसाङ्गिरसत् इन्द्रस्ता दूपयतु वरुणस्ता दूपयतु विष्णुस्ता दूपयतु। महादेव मृडानीशे जगदीश निरञ्जन धूपं ग्रहाण देवेशे साजं गौरकल्पेतं समशिवरात्रि देवताभ्या धूपं परिकल्पयामि नमः। वह गो रतनदीप कोपूर यह तुलन कुन पे जलित तो रटुन सह आलनावन। तेजोसे शुक्रमसे ज्योतिरसे दामासे प्रेम देवानामनादिष्टं देवेशं देवताभिस्ता देवताभ्यो ग्रहणामि। हरणिबाहु सिनानि गिरिश गिरिजापते दीपं ग्रहाण कर्पूर कपिलाजे त्रिवर्तकं समशिवरात्रि देवताभ्या रतनदीपं कर्पूरं परिकल्पयामि नमः। वह गो चामर तुलियो पोशहना अथस मन तो चामर भगवान शंकरस करुन देवस्तासहितो प्रसिद्धो भाव्याम पुष्णास्ताव्याम आदि। ओम व्याप्त चराचर भव विशेषं चिन्मयम् एकमनन्तं अनादिं भैरवनाथं अनाथ शरण्यं तन्मये चित्त तया हृदि वन्दे। तन्मयम् एतत् शेषम् इदानीं भाति मम त्वत् अनुग्रह शक्त्या त्वं च महेशे सदैव ममात्मा स्वात्ममयं मम तेन समस्तं स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृति बीते अशी कथास्ते सत्स्वपि दुर्धर दुःख विमोह त्रास वेदायसु कर्म गणेशो अन्तक मां प्रतिमादेशम् एनां क्रोध कराल तमां विदधीहि शंकर सेवन चिंतन धीरो भीषण भैरव शक्ते मयोस्मि। इत्थं वपुड भवन्मयि संवेदिदित्य धारित भूरितमिश्रा मृत्युयमान्तक कर्म पिशाचये नाथ नमस्तु न जातु बिबिमे। प्रोद्यत सत्य विबोध मरीचि प्रोख्यत विश्व पदार्थ सतत्वा भाव परामृत निर्भर पुरने त्वय्यहम् आत्मनि निर्वृत्यम् एमि। मानस गोचरम एते यदैव क्लेशे तनो ताप विदात्रे नाथ तदैव मम ततो अभेदो स्तोत्र परामृत वृष्टिरुदीते शंकर सत्यम इदं व्रत दान स्नान तपो भव ताप विनाशी तावक शास्त्र परामृत चिंता सिद्धि चेतसि निर्वृत्ति दारा नृत्यति गायति हृषति गाढं संव्यथेयं मम भैरवनाथ त्वां प्रियम् अप्राप्य सुदर्शनम् एकं दुर्लभम् अन्यजनैः समयज्ञं वसुरस पौषे कृष्ण दशम्याम् अभिनव गुप्तास्त्वम् इमम् अकरोत् येन विभो भाव मरुसंतापं शमयति जठयति जनस्य दयालु। अतिभीषण काटो भाषण। यम किंकर पटली क्रतुता दान परिपीडन मरणागम समये उमया सह मम चेतसि यम शासन निवसन् शिव शंकर शिव शंकर हर मे हर दूरितम अति दुर्नाये चाटोलीन्द्रे रिपुसं चाय दालिते पविकार काशे पाटो जल्पित खलगार हानो चलेते शिवया सह मम चेतसि शिशिषे खारो निवसन् शिव शंकर शिव शंकर हर मे हर दूरितम भव बै जान सोरो रंजन खलवै चान पुरोहन धनुजा ताक मादोनांतक रविजा ताक भगवन गिरिजा वार करुणा कर परमेश्वर बयेहन शिव शंकर शिव शंकर हर मे हर दूरितम शक्रशासन क्रतु शासन चतुरा श्याम वेशे कलिवे ग्रह बाबो दूरग्रह रिपुदुर बाल समये निज क्षेत्र जीवानी तो शिशुधर कंपित हृदय शिव शंकर शिव शंकर हर मे हर दूरितम भव संभव विविधमय परिपीडित वपुषं दयितात् माजे मामुताबर कलुषीकृत हृदयं कुरु मां निज चरणार्चन निरतं भव सततं शिव शंकर शिव शंकर हर मे हर दूरितम्। चामरं रजनीनाथ मरीचिप्रभम् उत्तमं हेमदण्डयुतं देवो ग्रहाण गिरिजापते समशिवरात्रि देवताभ्या चामरं परिकल्पयामि नमः। पोष्येन चढावून बी नवरत्नमयं दिव्यं मुक्तादालयविभूषितं ग्रहाण छत्रं भगवन् शिवभद्रासन प्रदु समशिवरात्रि देवताभ्या छत्रं परिकल्पयामि नमः। एताभ्या समशिवरात्रि देवताभ्या आदर्शं परिकल्पयामि नमः। वंश तर्पण करेंगे। एताभ्या समशिवरात्रि देवताभ्या धूप दीप संकल्पात् सिद्धिरस्तु। धूपो नमः दीपो नमः। पोष्येन चढावून बी एताभ्या समशिवरात्रि देवताभ्या वासु नमः। एतासां देवतानाम् अर्कितानाद्यर्चन विधि सर्वा परिपूर्ण अस्तु। वंशु अथ यमन वटकुरु वटक बगैर पन्ने रीति अनुसार तुम दोद कंद यह तुम त्रावान यमिस यमिस त्रावन तिम यीव तो तिम त्रयु अत। क्षीराजे मदसम्मिश्रं शुभ्रदध्ना समन्यतं षट्रसैः समायुक्तं ग्रहाणानं निवेदये। समशिवरात्रि देवताभ्या मात्रा मदपर्कं सर्वं समर्पयामि नमः। पोषदश्येन त्रैविभिः हर विश्वाखिलाधार निराधार निराशे पुष्पाञ्जलिमिमं शम्भो ग्रहाण वरदो। समशिवरात्रि देवताभ्या पुष्पाञ्जलिं समर्पयामि नमः। मन किं प्रदीक्षण करुण यानि कानि च पापानि ब्रह्महत्यादिकानि च तानि तानि प्रणश्यन्ति शिवशार्द प्रदीक्षणम्। शंकर भगवान भी पोषण। ओम यो रुद्रो अग्नौ यप्सो यो ओषधीषु यो वनस्पतिषु यो रुद्रो विश्वा भवनावेशे तस्मै रुद्राय नमो अस्तु देवा। आत्मात्म गिरिजामते सहचरा प्राणा शरीरं ग्रहं पूजाते विश्वोपभोगरचना निद्रा समाधिस्थिति संचारा पदयु प्रदक्षिण विधि स्तोत्राणि सर्वा गिरा यत् कर्म करोमि तत्तत् अखिलं शम्भु तवाराधनम्। उपाभ्यां जानुभ्यां पाणिभ्यां शरसा उरसा वचसा नमस्कारं करोमि नमः। वयुस्थालस्मन् कोमलफुलिं संकल्प करें तद्दिन लविहना नम नमः नम नमः आजम आजम अनम अद्यने अजथा संकल्पाशिरसु अनहीनं क्रियाहीनं विधिहीनं द्रविहीनं मंत्रहीनं यद्गतं तत्सर्वम् अक्षद्रं सम्पूर्णमस्तु। खास अथस पे दरिस खासस मन पोहन त्रावुन। शन्नो देवीरभिष्टयि आपो भवन्तो पीतयि शम्योरभि स्रवन्तन। अपूषण सारनी बटक वगैरह सारसी लव दिन अपूषाणम नमः आचमयम नमः। वन बे खास अथस पे दरिस खासस मन पोहन त्रावुन। शन्नो देवीरभिष्टयि आपो भवन्तो पीतयि शम्योरभि स्रवन्तन। पद बे पोसहना किंसा समशिवरात्रि देवताभ्या दक्षिणायै चलहन रत निष्कर्णं ददानि एता देवता प्रदक्षिणानेन प्रियन्तां प्रेतः सन्तु। कलशस पे पोश त्रावुन। तत्विष्णु परमं पदं सदा पश्यन्त सूर्यः दिवीव चक्षुराततं तत्विप्रासु विपन्यवो जाग्रिमांसाः समिन्दते विष्णुर्यत् परमं पदमेः। पोश त्रावुन शंकर भगवान। नाथं नाथं प्रभुवननाथ भूतशतं त्रिशूलधरं वपवीति क्रतु भोगिनं हिन्दु कलाशेखरं वन्दे ॐ नमः शिवाय। वन गो वैष्णदेव खतर अन जिंबक हना हच फल हना तो मिर्च हना त्रावन ये तथ पे नार जालन तथ गई ब्रोंठ कन थवन दक्षिण किन पानस इत्थै तथ गो यानी पानस दक्षिण किन इत्थै कवल हना थवन तथ मन त्रावन अर्घ फल हना तो बे त्रावन पूंछ सोचती बे पोश हना त्रे संवासजामि हृदयं संष्टमनोऽस्त्वा संष्टा तन्वा सन्तु वा संष्टा प्राणो अस्तु वा संया वा प्रिया तन्वा संप्रिया हृदयानि वो आत्मा वो संप्रिया संप्रिया तन्वो मम। दर्भ तुझ हन ज अग्नस मन जालनि निर्दग्धम रख्यो निर्दग्धार हाथी अपाग्नि अग्निमादं जहि निष्क्रिव्यादं सीधा देवयजनं वह यह गई अग्नस दक्षिण किन त्रावन तो करुण प्राणायाम। वन गो यह जन कबल यथ मज पून तुम थोमुत अत अगर पोश आस या दर्भ आस या विष्टुर आस मज अम सह अग्नस लवि हन नाम रत्नता सत्यन परसमोहामि सत्यम त्वर्तेन परसमोहामि रत्ताभ्यांता परसमोहामि रत्नता सत्यन पर्यख्यामि सत्यम त्वर्तेन पर्यख्यामि रत्ताभ्यांता पर्यख्यामि रत्नता सत्यन परिषिंचामि सत्यम त्वर्तेन परिषिंचामि रत्ताभ्यांता परिषिंचामि। वन गई दर्भ तुझ हन चोर पूरी किन यानी ब्रोंठ किन गोडनथ अत अग्नस पूरी किन पत दक्षिण किन पत पश्चिम किन पत वत्तर किन यह संतति रसे सा संतति सूत्रनामी। अत गो वन अग्नस ते हना लागन पोश हना अर्घ हना त्रावे अग्निश कारुडाय सासिताय पावकाय त्रिनेत्राय तेजरूपाय शक्त्यसाय समालबनम गंधो नमा अर्घो नमा पुष्पम नमा। वन अति वैष्णव खतर अन तह वत बत हना सह थवन अत थालस मन सुन तह तथ सत तथ गई कर तथ गई दरबिस ज तुज हन जालनि अग्नस पे तम थवनि तथ मज छुक या लगावन तथ पे त्रावन वैष्णदेव सिद्धस्य सर्वतोग्रस्य अन्नस्य जुहुतिपाकस्य गतीन समलिपि स्वस्तिस्तु शतमभिघार्ये। वन गई अमी बत मज या यम तह वर बगवार अमी अन्न मज अग्नस त्रावन आहुति वत्तर किन अग्नये स्वाहा पत दक्षिण किन सोमाये स्वाहा मंजस वन मित्राय स्वाहा वरुणाय स्वाहा इंद्राय स्वाहा इंद्राग्निभ्यां स्वाहा ऋषिदेव्या स्वाहा प्रजापति स्वाहा अनुमते स्वाहा धान्तर्ये स्वाहा वासुष्पति स्वाहा वासुदेवाय स्वाहा लक्ष्मी सहिताय नारायणाय स्वाहा। वन गो प्रयत्न खतर अनु सोरे सुन बत यह कैसा तुम बनोमुत तम सारी थालस मज अनुन तो वन प्रयत्न हावन तो सारी यम समित तो कर प्रयत्नस थप कर मर सारी थपे घंटा अगर सह वाय अमृतीशमुद्रिया अमृतीकृते अमृतमस्तु अमृतायतां नैवेद्यं सावित्राणि सावित्रसे देवता सवितु प्रस्विष्णुभावभ्यां पुष्णस्ताभ्यां आददि महागणपति कुमाराय श्री सरस्वती लक्ष्मी विश्वकर्मणि धारदेवताभ्या प्रजापति ब्रह्मणि कलशदेवताभ्या ब्रह्मविष्णु महेशदेवताभ्या चतुर्विधीश्वराय रत्पति नारायण फाल्गुनी शक्तिसहिता चक्रणी। क्रियासहिताय गोविंदाय गर्गाय त्र्यंबकाय वर्णाय पुरुषाग्निशाता दिव्या पितृगण देवताभ्य ओम भगवते वासुदेवाय लक्ष्मी सहिताय नारायणाय भवाय देवाय पार्वती सहिताय परमेश्वराय विनायकाय वल्लभाय श्री महागणेशाय क्लीं कामकुमाराय भगवती हामिंसा सूर्याय प्रभासहिताय आद्याय भगवते हमाय कामाय चारुंगी टंगधारिणी ताराय पार्वती इक्ष्णेष्टु शारिका भगवती शारदा भगवती श्रीमहारागी भगवती श्रीझाला भगवती व्रीडा भगवती वैखरी भगवती गंगा भगवती यमुना भगवती कालिका भगवती सिद्धलक्ष्मी महालक्ष्मी महात्रिपुर सुंदरी सहस्रनाम्नी देवी भवानी अलंकरी देवी भवानी किमंकरी भगवती सर्वशत्रुघातिनी राष्ट्राधिपति भैरवा इंद्रादिव्या दशलोकपालिभ्या आद्यादिभ्यो नवग्रह देवताभ्या ब्रह्मध्रुवाभ्याम अनंतागस्ताभ्याम ब्राह्मणी कुर्माय ध्रुवाय हरि लक्ष्मी शिक्षादिभ्या पंचचत्वारिंशत् वास्तुष्पद यागदेवताभ्या ब्रह्मादिभ्या मातृभ्या गौर्यादिभ्या मातृभ्या ललितादिभ्या मातृभ्या दुर्गाक्षेत्र गणेश देवताभ्या राका देवताभ्या त्रिका देवताभ्या शनिवाली देवताभ्या यामी देवताभ्या रौद्री देवताभ्या वारुणी देवताभ्या भारस्पत देवताभ्या ओम भूर्देवताभ्या ओम भू देवताभ्या ओम स्वर देवताभ्या ओम भूर्भुवस्वर देवताभ्या अखंड ब्रह्मांड याग देवताभ्या महागायत्री सावित्री सरस्वती हीरकादिभ्या वटकादिभ्या उत्पन्नम अन्नम अमृतम दिव्यम प्राकीरु धरिमंथना अनम अमृत रूपेण ओम नैवेद्यम प्रतिगृह्यताम्। ओम तत्सद् ब्रह्म अदेतावत्तिथवद्ये फाल्गुनमासे कृष्णपक्षे चतुर्द्वादश्यां त्रयोदश्यां रविवासरान्यतायां शिवरात्रि व्रतनिमित्तम् ओम नमो नैवेद्यं निवेदयामि नमः। मंगो अग्नस दक्षिण किन दर्ब वहरावनि तथ करनि तिहिर पूर कुन यपर सीढ़ी खसान पूर्वाग्रान दरबान आसीढ़ी तथ यम जन ژۄچہِ ؤرۍ لۄکٕٹ یِمن کرٕنۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ دٔچھِنۍ پٮ۪ٹھٕ کھووُر کُن ترٛےٚ ترٛےٚ ٹُکرٕ ترٛاوٕنۍ یِتھ پٲٹھۍ زَن سرپہٕ سُنٛد آکار پٲٹھۍ چھِ یِم 36 ٹُکرٕ ترٛاوٕنۍ ترٛےٚ پٮ۪ٹھٕ ترٛےٚ تَلہٕ ترٛےٚ تَلہٕ دٔچھنہِ کھووُر دٔچھنہِ کھووُر دٔچھِنۍ کھووُر پَکُن تہٕ ترٛاوٕنۍ ترٛےٚ ترٛےٚ ٹُکرٕ۔ तक्षाय नमः उपतक्षाय नमः अम्बा नमासि नमस्ते दुला नमासि नमस्ते नेतन्त्री नमासि नमस्ते चपलिका नमासि नमस्ते अब्रियन्ती नमासि नमस्ते मेदयन्ती नमासि नमस्ते वर्षन्ती नमासि नमस्ते नन्दिनी नमस्ते सबगे नमस्ते सुमङ्गले नमस्ते पदुङ्करे नमस्ते श्री हिरण्यकेशे नमः वनस्पतिभ्यो नमः धर्माय नमः अधर्माय नमः मृत्यवे नमः मरुद्भ्यो नमः वरुणाय नमः विष्णवे नमः वैश्वनाय राज्ञे नमः भूतिभ्या नमः इंद्राय नमः इंद्रपर्षिभ्या नमः सोमाय नमः सोमपर्षिभ्या नमः वर्णाय नमः वर्णपर्षिभ्या नमः ब्राह्मणे नमः ब्रह्मपर्षिभ्या नमः आकाशाय नमः ध्वञ्चरिभ्या भूतिभ्या नमः नक्तञ्चरिभ्या भूतिभ्या नमः शस्त्रं शस्तख्यादिभ्यो अन्नं नमः आचमनीयं नमः पारचनात्रामि आचमनीयं नमः। दक्षिणाग्रान दरभान आस्तीजिए दक्षिण कुन थवनि तिहिर बिछावन अत त्रावन तेल फलहना अत दरबि पे तेल फलहना बे जल छींट दिन छिक दिन समस्त माता पितृभ्या धातृ देवीभ्या पितृभ्या भूपृष्ठे दर्भास्तरणी तिलोदकीन अवनी जनम स्वधा। अत दरबि पे यस दक्षिण किन यम तिहिर करमत तुम अत गो अंगूठ नठ सत स्पर्श कर वुशंतस्ता हवामहे वुशंता समधीमहे वुशन वुशत आवह पितरन हविष्यतवे अकिस कवल मज गो वन तेल फलहना ओम दद पोन माश घ्याव ژۄچہِ टुकड़ٕ जमा करित तिलास्तोयम तथा क्षीरम धूपदीपो बलिस तथा मधुसर्पे समायुक्तम अष्टांगम अनसंभवम यम गई अत पे त्रावन। लेकिन अख कत गि याद थवन यम सात यह त्रो तुम खोवुर कुठ गि आसन बन कुन पृथ्वी सह देवताभ्या पितृभ्यश्च महायोगिभिः च नमः सुधा च स्वाहा च नित्यमेव भवत्यः। देवताभ्यः पितृभ्यश्च महायोगिभ्यः च नमः सुधा च स्वाहा च नित्यमेव भवत्यः। देवताभ्यः पितृभ्यश्च महायोगिभिः च नमः सुधा च स्वाहा च नित्यमेव भवत्यः। तत्सद्ब्रह्मवदिता चतुर्वदे फाल्गुनमासे कृष्णपक्षे चतुर्त्रयोदश्यां रविवासरान्यतायां यमन पितरन वन थवन यम अनकन सह गो तिथे पे तिमन अन्न थवन त्रावन रचहना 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 पितामहो एतति अन्नम ये चेतानो पितामहो एतति अन्नम ये चेतानो माता एतति अन्नम ये चेतानो यमिस यमिस तुह थवन छु यानी तुहंद बुजुर्ग यम जन मृत आसन अंतर्ध्यान गामुत आसन तिमन सारनी हिंद नाव हेत यम त्रावन मातृपख्यासी की च तीचानी पितृपक्षा घरशिश्रबंधूनाम ये कुरीषु समुद्भवा ये प्रेतभावमापन्ना ये चानी साधवर्जता अन्नदानेन ते सर्वे लभन्तां तृप्तिमुत्तमां समस् माता पितृभ्या धातृदैवतिभ्या पितृभ्या अन्नं सदा अथ गो स्वर्शाम वं गो अथ अर्घ त्योक्त पोष समस्माता पितृभ्या समालमनं गंधस्वदा समस्माता पितृभ्या अर्घ्यस्वदा पुष्पस्वधा वन करिमारा बे तर्पण समस्माता पितृभ्या दीपस्वदा धूपस्वधा फल वल अगर थवन समस्त माता पितृभ्या बहिभूज फलमूल बले नैवेद्यम आहार हाधे अन्नम सदा बे तेल फलना पूय माश रचहना त्रावन अत काबली मन सह त्रावन अथ पे। समस्त माता पितृभ्यः जल मधु मिश्रम उदकम आपाह आचमनीयम जलम स्वधा बीतियल फलना पूं ओम ददिमाश रचना काव्य कावलिम तर्पण समस्त माता पितृभ्या हिमपानं सदा क्षीरपानं सदा मधुपानं सदा तुलुदकं सदा वदकतर्पणं सदा हिमं हिमं रजतं रजतं सबेन दक्षिणी वन करी मारा बे तर्पण। वसंताय नमः, ग्रीष्माय नमः, वर्षाभ्यो नमः, शरदे नमः, हेमंताय नमः, शिशिराय नमः, शरशतभ्यो नमः। अग्नस मज बे त्रावन तच टुकर लொकट लொकट तुम बनैमत या बत अतस तो तमिच आहुति त्रावन अग्नये शिष्यकृते स्वाहा। बस अथन सरशावन प्राणायाम। त्रे लटि अग्नस बे लाव दी। रतंता सतीन विमंचामि सत्यम तरतीन विमंचामि रत्साभ्यांता विमंचामि। यस अत अंदिन गोडनथे दरबिस 4 तुज तम त्राय तम आसन वे तो तुलन कोशिश करें। यज्ञस्य संततेरसे यज्ञस्ता संतते नयामि। यम दरबि तुज गई अग्नस त्रावन अग्नस दस दायरस रोजन। धर्मं देहि धनं देहि पुत्र पौत्रांच देहि मे आयुरारोग्यमैश्वर्यं देहि मे हविवाहनो तेजोसे तेजोमयि देहि। ये आत्मानं भगवन् सन्निधत्सु। पृथ्वी पर गई बे अन्नहन त्रावन अथुई अन्न कनन नश भगवन् यज्ञमो एतते अन्नं नमः पारचना त्रा एतते आचमनीयं नमः। जोन गो हटिस मन थाव पृथ्वी पर गई बे अन्नहन त्रावन अथ सनकादिभ्या ऋषिभ्या अन्नं नमः पाहन मह त्रावन आचमनीयं नमः। वह गो दक्षिण योन थवान चोट अन सह रटुन तो तथ कर थपि हन तथ टोक लागुन तो पोश लगावन। या काचक योगिनी रौद्रा सौम्या घोरतरा परा खिचरी भूचरी रामा तुष्टा भवन्तु मे सदा। आकाश मातृभ्या अन्नम नमः समालबनं गंधो नमः अर्घो नमः पुष्पम नमः। बे अख कावली हन तथ मज थवन भगवान शंकर सद खतर बतहन। शिवरात्रि देवताभ्या बल्यम समर्पयामि नमः। अतत गो वो गोग्रास अथी बेहन your कुन पसर पे त्रावन बे बत बत रचना रचना सौरभीया स्वर्गशता पवित्रा पनिराशिया प्रतिग्रहणंतु मे ग्रासम घावा त्रैलोक्यमात्रा गुब्या अन्नं नमः ऐन्द्राभार्णवायव्या याम्या नैऋतिकाशि वायुसा प्रतिगृह्णन्तु इमं पिण्डं मयूरतं काकिभ्या अन्नं नमः शानौदौ शावशौलौ वैवसत् कुलोद्भौ ताभ्यां पिण्डं प्रदास्यामि स्यातामितो अहिंसकौ शुभ्या शनिकिभ्या अन्नं नमः। थव सह खोवर योन बे त्रावान इथे पे बटन अपसवीन रौरवाधीन सत्वानां प्रीतधार निवासिनां अर्थिनां याचमानानां अखियम उपतिष्ठतु। दक्षिणी योन बे त्रावान इथे पे बटन शनां च पत्तानां च शपचां पापरोग्यनां वायुसानां क्रमीणां च शनकै निक्षिपित भवे देवा मनुष्या पशवो वयांसे सिद्धा सैख्यो रघुदैत संगा प्रीता पिशाचा तरवा समस्ता ईचानमिच्छन्ति मया प्रदत्तं पिपीलिकाकीट पतङ्गकाजा भवुक्षता कर्मणि बद्धबद्धा प्रियान्तति त्रष्टमिदं मयानं दिव्याभिसृष्टं सखिनो भवन्तु येषां न माता न पिता न बन्धो नैवान सिद्धे न तथा नमस्ते तत्रफ्तेनं भविदत्तमेतत् यस्त्रफ्तं मदिता भवन्तु भूतानि सर्वाणि तथानम् एतत् अयं चिरिष्णु न ततोऽन्यथस्ति तस्मात् अहं भूतनिकायभूतम् अन्नं प्रेचामि भवाय तेषां चतुर्दशो भूतगणा एष तत्र स्थिता ईखिला भूतसङ्गा त्रस्त्यर्थम् अन्नं हि मया विसृष्टं तेषामिदं ते मदिता भवन्तु इति विचार्य नरो दद्यात् अन्नं श्रद्धा समन्विता वायुभूतोपकाराय गृहे सर्वाशयो यतः। खोर योन नठ किन त्रावान अत पे बत वगैरह अन कन पे यमाय धर्मराजाय मृतिवी चांतकाय च वैवस्ताय कालाय सर्वप्राणहराय औदुम्बराय नीलाय भ्रदनाय परमेष्ठिनी वृकुधराय भीमाय चित्रगुप्ताय भय नमः पाशस्कृतांताय प्रेतादे पति नमः श्री यमराज धर्मराज चित्रगुप्त अस्तु। दक्षिण योनि पवित्र कड़ुन तो वह गाव इन डुल्यान डुलजन यह तुह बनोमुत अत पदार्थ बनमित वगैरह तो यम सोरुई इन डुल्यान वुल्यान यह तुम पन रिवाज तमे रिवाज किन पन रीति तमे रीति किन त्राव बह पर ये विश्वाविनो भूता इतिशो अनुयायिना आहरन्तो भलिं तुष्टा प्रेक्षन्तो शिवमं युष्मन्निवसति क्षेत्रे क्षेत्रपाला सकिङ्करा तस्मै निवेदयामि भलिं पाणि समित् ख्यां क्षेत्राधिपति बलिं नमः राम राष्ट्राधिपति बलिं नमः सर्वे अभयवरप्रदा मही पुष्टिं पुष्टिपतियो ददातु। खौर्योनि नठ कहें अन करन गई बे पोशन त्राउन। आयु प्रजां धनं विद्यां स्वर्गमोक्षं सुखानि च प्रेषन्तो तथा राजं ननां पिता पितामहः एष पिण्डो मया दत्ता तव हस्ते जनार्दन व्यायां पितृरूपेण स्वयमेवोपगृह्यताम्। आत्मनश्चार्थलाभाय क्षेमाय विजयाय च शत्रूणां बुधिनाशाय पितॄन्वोद्धरणाय च पञ्चक्रोशं गया क्षेत्रं क्रोशमेकं गया शला यत्र तत्र सुमृतनित्यं पितॄणां दत्तमख्ययम्। दक्षिण थो सा यह जो दर्ब तुजहन अथस मज रटनि तथ सह थवन तुम्र फल। ओम भू पुरुषं विसर्जयामि नमः, ओम भुवा पुरुषं विसर्जयामि नमः, ओम सा पुरुषं विसर्जयामि नमः, ओम भू पुरुषं विसर्जयामि नमः, भुवा पुरुषं विसर्जयामि नमः, सा पुरुषं भू पुरुषं विसर्जयामि नमः, भुवा पुरुषं विसर्जयामि सा तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्सद्ब्रह्म अधीतावचथवद्ये फाल्गुनमासे कृष्णपक्षे त्रयोदशां रविवासरान् भवसि देवसी उग्रस देवसी भीमस देवसी कालरात्र्या तालरात्र्या शिवरात्र्या समशिवरात्रि देवतानाम् अछद्रं सम्पूर्णम् अस्तु एवम् अस्तु। गो तुम तर्पण करेंगे एताभ्यो देवताभ्या उदकं नमः उदकतर्पणं नमः। ओशहना आज्ञामि देतामनाथ नैवेद्य बख्येनि श्रीयात्रा सिद्ध्यार्थं भगवान् क्षन्तमार्हसि। अपनुष्म शरण्योऽसि सर्वावस्था सर्वदा भगवन्तां प्रपन्नोऽस्मि रक्ष मां शरणागतं। हर शम्भो महादेव शरणागतवत्सल नायात्रातास्मि केच सृजित परमेश्वर। अक्षराङ्कं निमग्नोऽस्मि दस्तरे भवकरद मे प्रसीद कृपया शम्भो पदाग्रे नुदरसो मां। यत्कृतं यत्करिष्यामि तत्सर्वं न मया कृतं त्वया कृतं तु फलभक्त्वमेव परमेश्वर। शब्दब्रह्ममये स्वेच्छे दिव्यत्रपुरसुन्दरि यथाशक्ति जपं पूजां गृहण परमेश्वरि। सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणे नमोस्तुते। महाबले मुहोत्साहे महाभयविनाशिनि त्राहि मां देवी दोषप्रीखे शत्रूणां भयवर्धिनि दर्शनात् पापशमनि जपास्मृतिविनाशिनि पूजिता दुःखदौर्भाग्ये हरात्र पुरसुन्दरि। आहनं नैव जानामि पूजनं पूजाभागं न जानामि क्षम्यतां परमेश्वर। उभाभ्यां जानुभ्यां पाणिभ्यां शरसा उरसा वचसा नमस्कारं करोमि नमः। वह करियो महाराज तर्पण निर्माल निर्माल के स्थान ओम नमो ब्राह्मणे नमस्तग्नये नमः पृथिवे नमः ओषधिभ्या नमो वाचे नमो वाचस्पत्ये नमो विष्णवे बृहते कृणोमि। नमो ब्राह्मणे नमस्तग्नये नमः पृथिवे नमः ओषधिभ्या नमो वाचे नमो वाचस्पत्ये नमो विष्णवे बृहते कृणोमि। ओम नमो ब्राह्मणे नमस्तग्नये नमः पृथिवे नमः ओषधिभ्या नमो वाचे नमो वाचस्पत्ये नमो विष्णवे बृहते कृणोमि। एतासामेव देवतानां सामीप्यं सारिष्टां सायुज्यं सलोकताम् आफ्नोति एवं विद्वान् स्वाध्यायं खुदीते। यह महाराज सारी कलश लव रटन खतर तुम तुलिव यह गड़ तो अत मज पोन अम दिव सारे लव बह पर मगर सारे गि आसन प्यो कोर्मुत तो नारवन हन गंडमुत अम पे गई वन कलश लव। मंत्रार्था सफला सन्तु पूर्णा सन्तु मनोरथा शत्रूणां भुजिनाशुस्तु मित्राणां वदयस्तव। आयुरारोग्यम् ऐश्वर्यम् एतत् तृतीयम् अस्तु ते जीव त्वं शरदशतम्। 3 बार पढ़िए। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। शिवोऽहं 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 शिवोऽहं। मनोबुद्धिहंकार चित्तानि नाहं मनोबुद्धिहंकार। चित्तानि नाहं न च श्रोतृजिह्वे न च घ्राणनेत्रे न च श्रोतृजिह्वे न च घ्राणनेत्रे न च व्योम भूमिर्न तेजो न वायो न च व्योम भूमिरे न तेजो न वायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर् न वा पञ्चकोश न वा सप्तधातुर् न वा पञ्चकोश न वा पाणिपादं न चोपस्थपायो न वा पाणिपादं न चोपस्थपायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे देशि रागौ न मे लोभमोहौ न मे देशि रागौ न मे लोभमोहौ मदो नैव मे नैव मासरै बाबा मदो नैव मे नैव मासरै बाबा न धर्मो न चार्थो न कामो न मोक्ष न धर्मो न चार्थो न कामो न मोक्ष चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञा न मन्त्रो न तीर्थं न वेदा न यज्ञा अहं भोजनं नैव भोजं न भोक्ता अहं भोजनं नैव भोजं न भोक्ता चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं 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 न मृत्युर्न शङ्का न मे जातिभेद न मृत्युर्न शङ्का न मे जातिभेद पिता नैव मे नैव माता च जन्म पिता नैव मे नैव माता च जन्म न बन्धुर्न मित्रं गुरु नैव शिष्य न बन्धुर्न मित्रं गुरु नैव शिष्य चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् अहं निर्विकल्पे निराकाररूपो अहं निर्विकल्पी निराकाररूपो लगत्वाच सर्वत्र सर्वेन्द्रियाणां लगत्वाच सर्वत्र सर्वेन्द्रियाणां न चासङ्गतं नैव मुक्तिर्न मेया न चासङ्गतं नैव मुक्तिर्न मेया चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् इति श्रीमच्छङ्कराचार्य विरचिताम् निर्वाणाष्टकं सम्पूर्णम्। ॐ यो रुदुर्हो अग्नौ ये अप्सो ये ओषेदिष यो वानस्पतिषो यो रुदुरो विश्वा बहुना विवेश तस्मै रुद्राय नमो अस्तु देवः। ॐ शान्ति शान्ति शान्तिः।